श्रीगणेशाय नमः। अथ श्री मृत्युरक्षाकारकं कवचं विनियोगः। अस्य श्री मृत्युञ्जयमन्त्रस्य वामदेव ऋषिः गायत्रीश्छन्दः मृत्युञ्जयो देवता साधकाभीष्टसिद्ध्यर्थे पाठे विनियोगः। भगवन् देवदेवेश देवताभिः प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं मृत्युरक्षाकरं देव सर्वाशुभविनाशनं कथयस्वाद्य मे नाथ यदि स्नेहोऽस्ति मां प्रति। श्रीश्वर उवाच शिरो मे सर्वदा पातु मृत्युञ्जय सदाशिवः सत्रक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजो मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा यायुरक्षतु मे सदा बिल्ववृक्षशमासेनो दक्षिणामूर्तिरप्ययः सदा मे सर्वतः पातु षट्त्रिंशद्वर्णरूपधृक् द्वाविंशत्यशरो रुद्रः कुक्षौ मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजपूरे अर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्तिप्रदायकः सत्रक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादो मे परिरक्षतु ॐ जुंक्षः महाबीज स्वरूपस्त्रिपुरान्तकः ऊर्ध्वमूर्धनिचेशानो मम रक्षतु सर्वदा दक्षिणश्यां महादेवो रक्षेन्मे गिरिनायकः अघोराख्यो महादेवः पूर्वश्यां परिरक्षतु वामदेवः पश्चिमश्यां सदा मे परिरक्षतु उत्तरश्यां सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातर्मध्याह्नकाले तु यः पठेत् शिवसन्निधौ सभीष्टफलमाप्नोति कवचस्य प्रसादतः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे सर्वसिद्धिकरं पुण्यं सर्वारिष्टविनाशनं योगनीभूतवेतालः प्रेतकूष्माण्डत्पन्नगः न तस्य हिंसां कुर्वन्ति पुत्रवत्या लयन्ति ते पठित्वाभ्यर्चयेद्देवी यथा विधि पुरःसरं लक्ष्यञ्च मूलमन्त्रस्य पुरश्चरणमुच्यते तद्धारणेत् महादेवी मृत्युरोगविनाशनम् एवं यः कुरुते मर्त्यः पुण्यां गतिमवाप्नुयात् इति ज्ञातं महादेवी तस्य वक्त्रे स्थितं सदा कवचस्य प्रसादेन मृत्युमुक्तो भवेन्नरः अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितम् भगवन् देवदेवेश देवताभिः प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं मृत्युरक्षाकरं देव सर्वाशुभविनाशनं कथयस्वाद्य मे नाथ यदि स्नेहोऽस्ति मां प्रति। श्रीश्वर उवाच शिरो मे सर्वदा पातु मृत्युञ्जय सदाशिवः सत्रक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजो मे परिरक्षतु
मृत्युञ्जयस्त्रिबीजात्मा यायुरक्षतु मे सदा बिल्ववृक्षशमासेनो दक्षिणामूर्तिरप्ययः सदा मे सर्वतः पातु षट्त्रिंशद्वर्णरूपधृक् द्वाविंशत्यशरो रुद्रः कुक्षौ मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजपूरे अर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्तिप्रदायकः सत्रक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादो मे परिरक्षतु ॐ जुंक्षः महाबीज स्वरूपस्त्रिपुरान्तकः ऊर्ध्वमूर्धनि चेशानो मम रक्षतु सर्वदा दक्षिणश्यां महादेवो रक्षेन्मे गिरिनायकः अघोराख्यो महादेवः पूर्वश्यां परिरक्षतु वामदेवः पश्चिमश्यां सदा मे परिरक्षतु उत्तरश्यां सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातर्मध्याह्नकाले तु यः पठेच्छिवसन्निधौ सभीष्टफलमाप्नोति कवचस्य प्रसादतः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे सर्वसिद्धिकरं पुण्यं सर्वारिष्टविनाशनं योगनीभूतवेतालः प्रेतकूष्माण्डत्पन्नगः न तस्य हिंसां कुर्वन्ति पुत्रवत्या लयन्ति ते पठित्वाभ्यर्चयेद्देवी यथा विधिपुरःसरं लक्ष्यञ्च मूलमन्त्रस्य पुरश्चरणमुच्यते तद्धारणेद् महादेवी मृत्युरोगविनाशनम् एवं यः कुरुते मर्त्यः पुण्यां गतिमवाप्नुयात् इति ज्ञातं महादेवी तस्य वक्त्रे स्थितं सदा कवचस्य प्रसादेन मृत्युमुक्तो भवेन्नरः अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदेच्छेदात्मनो हितम् भगवन् देवदेवेश देवताभिः प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं मृत्युरक्षाकरं देव सर्वाशुभविनाशनं कथयस्वाद्य मे नाथ यदि स्नेहोऽस्ति मां प्रति श्रीश्वर उवाच शिरो मे सर्वदा पातु मृत्युञ्जय सदाशिवः सत्रक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजो मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा यायुरक्षतु मे सदा बिल्ववृक्षशमासेनो दक्षिणामूर्तिरप्ययः सदा मे सर्वतः पातु षट्त्रिंशद्वर्णरूपधृक् द्वाविंशत्यशरो रुद्रः कुक्षौ मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजपूरे अर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्तिप्रदायकः सत्रक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादो मे परिरक्षतु ॐ जुंक्षः महाबीज स्वरूपस्त्रिपुरान्तकः ऊर्ध्वमूर्धनि चेशानो मम रक्षतु सर्वदा दक्षिणश्यां महादेवो रक्षेन्मे गिरिनायकः
अघोराख्यो महादेवः पूर्वश्यां परिरक्षतु। वामदेवः पश्चिमश्यां सदा मे परिरक्षतु। उत्तरश्यां सदा पातु सद्यो जातस्वरूपधृक्। इत्थं रक्षाकरं देवी कवचं देवदुर्लभम्। प्रातर्मध्याह्नकाले तु यः पठेच्छिवसन्निधौ सभीष्टफलमाप्नोति कवचस्य प्रसादतः। कवचं धारयेद्यस्तु साधको दक्षिणे भुजे सर्वसिद्धिकरं पुण्यं सर्वारिष्टविनाशनं। योगनीभूतवेतालः प्रेतकूष्माण्डोत्पन्नगः न तस्य हिंसां कुर्वन्ति पुत्रवत्या लयन्ति ते। पठित्वाभ्यर्चयेद्देवी यथा विधिपुरःसरं लक्ष्यञ्च मूलमन्त्रस्य पुरश्चरणमुच्यते। तद्धारणेत् महादेवी मृत्युरोगविनाशनम्। एवं यः कुरुते मर्त्यः पुण्यां गतिमवाप्नुयात् इति ज्ञातं महादेवी तस्य वक्त्रे स्थितं सदा। कवचस्य प्रसादेन मृत्युमुक्तो भवेन्नरः अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे। तव स्नेहान् महादेवी कथितं कवचं शुभम् न देयं कस्यचिद् भद्रे यदेच्छेदात्मनो हितम्। भगवन् देवदेवेश देवताभिः प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं। मृत्युरक्षाकरं देव सर्वाशुभविनाशनं। कथयस्वाद्य मे नाथ यदि स्नेहोऽस्ति मां प्रति। श्रीश्वर उवाच शिरो मे सर्वदा पातु मृत्युञ्जय सदाशिवः। सत्रक्षरस्वरूपो मे वदनं च महेश्वरः। पञ्चाक्षरात्मा भगवान् भुजो मे परिरक्षतु। मृत्युञ्जयस्त्रिबीजात्मा यायुरक्षतु मे सदा। बिल्ववृक्षसमासीनो दक्षिणामूर्तिरव्ययः सदा मे सर्वतः पातु। षट्त्रिंशद्वर्णरूपधृक् द्वाविंशत्यशरो रुद्रः कुक्षौ मे परिरक्षतु। त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा। चिन्तामणिर्बीजपूरे अर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्तिप्रदायकः। सत्रक्षरस्वरूपात्मा कूटरूपी महेश्वरः। मार्तण्डभैरवो नित्यं पादो मे परिरक्षतु। ॐ जुंक्षः महाबीज स्वरूपस्त्रिपुरान्तकः ऊर्ध्वमूर्धनि चेशानो मम रक्षतु सर्वदा। दक्षिणश्यां महादेवो रक्षेन्मे गिरिनायकः। अघोराख्यो महादेवः पूर्वश्यां परिरक्षतु। वामदेवः पश्चिमश्यां सदा मे परिरक्षतु। उत्तरश्यां सदा पातु सद्यो जातस्वरूपधृक्। इत्थं रक्षाकरं देवी कवचं देवदुर्लभम्। प्रातर्मध्याह्नकाले तु यः पठेच्छिवसन्निधौ सभीष्टफलमाप्नोति कवचस्य प्रसादतः। कवचं धारयेद्यस्तु साधको दक्षिणे भुजे सर्वसिद्धिकरं पुण्यं सर्वारिष्टविनाशनं। योगनीभूतवेतालः प्रेतकूष्माण्डोत्पन्नगः न तस्य हिंसां कुर्वन्ति पुत्रवत्या लयन्ति ते। पठित्वाभ्यर्चयेद्देवी यथा विधिपुरःसरं लक्ष्यञ्च मूलमन्त्रस्य पुरश्चरणमुच्यते। तद्
तद्धारणेत् महादेवी मृत्युरोगविनाशनम् एवं यः कुरुते मर्त्यः पुण्यां गतिमवाप्नुयात् इति ज्ञातं महादेवी तस्य वक्त्रे स्थितं सदा कवचस्य प्रसादेन मृत्युमुक्तो भवेन्नरः अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदेच्छेदात्मनो हितम् भगवन् देवदेवेश देवताभिः प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं मृत्युरक्षाकरं देव सर्वाशुभविनाशनं कथयस्वाद्य मे नाथ यदि स्नेहोऽस्ति मां प्रति श्रीश्वर उवाच शिरो मे सर्वदा पातु मृत्युञ्जय सदाशिवः सत्रक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजो मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा यायुरक्षतु मे सदा बिल्ववृक्षशमासेनो दक्षिणामूर्तिरप्ययः सदा मे सर्वतः पातु षट्त्रिंशद्वर्णरूपधृक् द्वाविंशत्यशरो रुद्रः कुक्षौ मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजपूरे अर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्तिप्रदायकः सत्रक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादो मे परिरक्षतु ॐ जुंक्षः महाबीज स्वरूपस्त्रिपुरान्तकः ऊर्ध्वमूर्धनि चेशानो मम रक्षतु सर्वदा दक्षिणश्यां महादेवो रक्षेन्मे गिरिनायकः अघोराख्यो महादेवः पूर्वश्यां परिरक्षतु वामदेवः पश्चिमश्यां सदा मे परिरक्षतु उत्तरश्यां सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातर्मध्याह्नकाले तु यः पठेच्छिवसन्निधौ सभीष्टफलमाप्नोति कवचस्य प्रसादतः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे सर्वसिद्धिकरं पुण्यं सर्वारिष्टविनाशनं योगनीभूतवेतालः प्रेतकूष्माण्डत्पन्नगः न तस्य हिंसां कुर्वन्ति पुत्रवत्या लयन्ति ते पठित्वाभ्यर्चयेद्देवी यथा विधिपुरःसरं लक्ष्यञ्च मूलमन्त्रस्य पुरश्चरणमुच्यते तद्धारणेत् महादेवी मृत्युरोगविनाशनम् एवं यः कुरुते मर्त्यः पुण्यां गतिमवाप्नुयात् इति ज्ञातं महादेवी तस्य वक्त्रे स्थितं सदा कवचस्य प्रसादेन मृत्युमुक्तो भवेन्नरः अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदेच्छेदात्मनो हितम् भगवन् देवदेवेश देवताभिः प्रपूजितः सर्वं मे कथितं देव कवचं न प्रकाशितं मृत्युरक्षाकरं देव सर्वाशुभविनाशनं कथयस्वाद्य मे नाथ यदि स्नेहोऽस्ति मां प्रति श्रीश्वर उवाच शिरो मे सर्वदा पातु
मृत्युञ्जय सदाशिवः सत्रक्षरस्वरूपो मे वदनं च महेश्वरः पञ्चाक्षरात्मा भगवान् भुजो मे परिरक्षतु मृत्युञ्जयस्त्रिबीजात्मा यायुरक्षतु मे सदा बिल्ववृक्षशमासेनो दक्षिणामूर्तिरप्ययः सदा मे सर्वतः पातु षट्त्रिंशद्वर्णरूपधृक् द्वाविंशत्यशरो रुद्रः कुक्षौ मे परिरक्षतु त्रिवर्णात्मा नीलकण्ठः कण्ठं रक्षतु सर्वदा चिन्तामणिर्बीजपूरे अर्धनारीश्वरो हरः सदा रक्षतु मे गुह्यं सर्वसम्पत्तिप्रदायकः सत्रक्षरस्वरूपात्मा कूटरूपी महेश्वरः मार्तण्डभैरवो नित्यं पादो मे परिरक्षतु ॐ जुंक्षः महाबीज स्वरूपस्त्रिपुरान्तकः ऊर्ध्वमूर्धनि चेशानो मम रक्षतु सर्वदा दक्षिणश्यां महादेवो रक्षेन्मे गिरिनायकः अघोराख्यो महादेवः पूर्वश्यां परिरक्षतु वामदेवः पश्चिमश्यां सदा मे परिरक्षतु उत्तरश्यां सदा पातु सद्यो जातस्वरूपधृक् इत्थं रक्षाकरं देवी कवचं देवदुर्लभं प्रातर्मध्याह्नकाले तु यः पठेच्छिवसन्निधौ सभीष्टफलमाप्नोति कवचस्य प्रसादतः कवचं धारयेद्यस्तु साधको दक्षिणे भुजे सर्वसिद्धिकरं पुण्यं सर्वारिष्टविनाशनं योगनीभूतवेतालः प्रेतकूष्माण्डत्पन्नगः न तस्य हिंसां कुर्वन्ति पुत्रवत्या लयन्ति ते पठित्वाभ्यर्चयेद्देवी यथा विधिपुरःसरं लक्ष्यञ्च मूलमन्त्रस्य पुरश्चरणमुच्यते तद्धारणेत् महादेवी मृत्युरोगविनाशनम् एवं यः कुरुते मर्त्यः पुण्यां गतिमवाप्नुयात् इति ज्ञातं महादेवी तस्य वक्त्रे स्थितं सदा कवचस्य प्रसादेन मृत्युमुक्तो भवेन्नरः अन्यथा सिद्धिहानिः स्यात् सत्यमेतन्मनोरमे तव स्नेहान् महादेवी कथितं कवचं शुभं न देयं कस्यचिद् भद्रे यदिच्छेदात्मनो हितम्।